ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिरहरिवन्तोष्टूयमानोऽप्यगुणोऽभिविजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य चतुर्थस्य पादस्य दशमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे तत्र सर्वादौ अस्माभिः सूत्रं यत् पठितं तद् पातेर्बले जुट्चा इति। पाधातोः असुन् प्रत्ययः भवति, तस्य च जुटागमः भवति बलार्थे गम्यमाने। पाजः पाजसी पाजांसि इत्यादीनि रूपाणि अत्र दृष्टानि। ततः उदके थुट्चा इति सूत्रं पठितं। पाधातोः असुन् इति प्रत्ययः भवति, तस्य थुटागमश्च भवति उदकार्थे अर्थात् जलार्थे गम्यमाने। पाथः पाथसी पाथांसि इत्यादीनि रूपाणि अत्र साधितानि। ततः अन्ये च इति अग्रिमं सूत्रं पठितं। पाधातोः असुन् इति प्रत्ययः भवति, तस्य च तत्र थुटागमः भवति अन्नार्थे गम्यमाने। नाम गतसूत्रेण यदुक्तं तदेव अत्र अर्थः भिन्नः। पाथो भक्तं, भक्तम् अर्थात् अन्नं। पाथः पाथसि पाथांसि अत्रापि भवन्ति रूपाणि। ततः अदेर्नुं धौ च इति अग्रिमं सूत्रं पठितम्। अदेः भक्ते वाच्ये असुन्नुमागमः धादेशश्च भवति इति पठितम्। अन्धः इति रूपं साधितम्। अन्धः अन्धसि अन्धांसि अन्नम् इति तस्य अर्थः भवति इति तत्र दृष्टम्। तदनन्तरं स्कन्देश्च स्वाङ्गे इति अग्रिमं सूत्रं पठितं। स्कन्दधातोः असुन् इति प्रत्ययः भवति। धातोः तत्र धकारान्तादेशश्चापि भवति, यतः तथा अनुवृत्तिः भवति गतसूत्रात्। स्कन्धः स्कन्धसि स्कन्धांसि इत्यादीनि रूपाणि तत्र साधितानि। ततः आपः कर्माख्यायाम् इति अग्रिमं सूत्रं पठितं। तत्र कर्माख्यायां गम्यमानायाम् आपधातोः असुन् इति प्रत्ययः भवति। धातोः च ह्रस्वश्च भवति, नुडागमश्च भवति प्रत्ययस्य। तत्र अपनः अपः बाहुलकात् आपः आपसि नाम दीर्घोऽपि भवति इति भावः। नुटः पक्षे अपनः, नुडभावपक्षे अपः, बाहुलकात् ह्रस्वः यस्मिन् पक्षे न भवति तत्र आपः इति च भवति। उत्तमं कर्म इत्येतस्मिन् अर्थे। तद् नपुंसकलिङ्गे एव इमानि अपि रूपाणि सिद्ध्यन्ति। ततः रूपे जुट् च इति सूत्रं पठितं। तत्र आप इति धातोः असुन् इति प्रत्ययः भवति, प्रत्ययस्य जुडागमश्च भवति इति पठितम्। तत्र अब्जः रूपं, रूपार्थे अब्जः इति रूपं साधितम् इति भावः। ततः उदके नुम्भौ च इति अग्रिमं सूत्रं पठितम्। आपधातोः असुन् इति प्रत्ययः भवति, धातोः ह्रस्वः, नुमागमः भकारान्तादेशश्च भवति, अतः अम्भः इति रूपं तत्र सिद्धं भवति। नहेर्दिविभश्च इति अग्रिमं सूत्रं पठितं। नः धातोः असुन् इति प्रत्ययः भवति, धातोः हकारस्य स्थाने भकारादेशश्चापि भवति इति। नभः इति रूपं सिद्धम् अत्र। ततः इण आगोपराधे च इति अग्रिमं सूत्रं पठितम्। इण धातोः असुन् इति प्रत्ययः भवति, धातोः स्थाने आग इति आदेशश्चापि भवति। आगः पापापराधयोः इति पठितम्। आगः आगसि आगांसि इत्येवं रूपाणि भवन्ति। ततः अमेर्हुक् च इति अग्रिमं सूत्रं पठितम्। अमधातोः असुन् इति प्रत्ययः भवति, धातोः हुगागमः च भवति। अंहः अंहसि अंहांसि इत्यादीनि रूपाणि अत्र दृष्टानि। पापार्थे इदं रूपं पठितं। ततः रमेश्च इति अग्रिमं सूत्रं पठितं। तत्र रम इति धातोः असुन् इति प्रत्ययः भवति, हुगागमश्च धातोः भवति। रंहः
वेगगत्यादिषु अर्थेषु इदं रूपं पठितं। ततः देशे हच इति अग्रिमं सूत्रं पठितं। रमधातोः असुन् इति प्रत्ययः भवति, धातोः हकारान्तादेशश्चापि भवति, देशार्थे गम्यमाने इति सूत्रस्य अर्थः दृष्टः। ततः अञ्चञ्जी युजि भृचिभ्यः कुश्च इति अग्रिमं सूत्रं पठितम्। गतसूत्रस्य रहः इति उदाहरणं साधितं, रमन्ते अस्मिन् इति रहः। अस्तु, अग्रे अञ्चञ्जी युजि भृचिभ्यः कुश्च इति सूत्रं पठितम्। अञ्च्यादिभ्यः असुन् कवर्गश्चान्तादेशः भवति। अङ्कः, अङ्गः, योगः, भर्गः इमानि रूपाणि नपुंसकलिङ्गे साधितानि। ततः भूरञ्जिभ्यां किच्च इति अग्रिमं सूत्रं पठितं। भू अपि च रनज आभ्यां धातुभ्याम् असुन् इति प्रत्ययः भवति, स च कित् भवति। भुवः रजः इति रूपद्वयं पठितं। तत्र गुणाभावः नलोपश्च इति प्रयोजनद्वयं कित्वस्य रूपद्वये अस्माभिः दृष्टं। ततः वसेर्णित् इति अग्रिमं सूत्रं पठितं। वस् इति धातोः असुन् प्रत्ययः णित् भवति। तत्र वासः वस्त्रं, वासः वाससि, वासांसि इत्यादीनि रूपाणि साधितानि। ततः चन्देरादेश्चछः इति अग्रिमं सूत्रं पठितं। चन्दधातोः असुन् इति प्रत्ययः भवति, धातोः आद्यस्य वर्णस्य चकारस्य छकारादेशश्च भवति, छन्दः इति रूपं तत्र साधितं। ततः अग्रिमं सूत्रं पठितं। पचि वचिभ्यां सुट् च इति। पच अपि च वच् आभ्यां धातुभ्याम् असुन् इति प्रत्ययः भवति, प्रत्ययस्य च सुडागमः भवति। पक्षः, पक्षः पक्षसि, पक्षांसि अपि च वक्षः हृदयम् इत्यर्थे च रूपं साधितं। तदनन्तरं वहि हाधायिभ्यश्छन्दसि इति अग्रिमं सूत्रं पठितं। वहि हा धाय एभ्यः धातुभ्यः असुन् इति प्रत्ययः भवति वेदविषये। अत्र वृत्तिकारमते सूट् अपि अनुवर्तते, परन्तु ग्रन्थकारमते तु सूट् नानुवर्तते। अतः वृत्तिकारमते अपि आदौ रूपाणि अत्र उक्तवान्। नाम वक्षाः अनड्वान्, हासाश्चन्द्रः, धासः पर्वतः इति प्राञ्चः कथयति। वस्तुतस्तु णिदित्यनुवर्तते इत्युक्तं, न तु सुट्। तेन वहेः उपधः वृद्धौ इतरयोः आतो युक्चिणि युकि च कृते तत्र वेदे रूपाणि अत्र दृश्यन्ते, अत एव छन्दसि इति ग्रहणं सार्थकं भवति। तेन नृवाहसा, स्तोमवाहाः, विहायाः, एवं खलु विश्वधायाः, विश्वधायसं, भूरिधायसम् इत्यादीनि रूपाणि सिद्ध्यन्ति। तानि अस्माभिः विस्तरेण चर्चितानि। ततः इण आसिः इति अग्रिमं सूत्रं पठितम्। इणधातोः आसि इति प्रत्ययः भवति, धातोः गुणः भवति, अयादेशः भवति। अयाः इति रूपं वह्न्यार्थे तत्र साधितम्। अयाः, अयासौ, अयासः पुल्लिङ्गे भवति। स्वरादिपाठात् अस्य अव्ययत्वं भवति इति तत्र दृष्टं। तदनन्तरं मिथुने सिः पूर्ववच्च सर्वम् इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र उपसर्गविशिष्टः धातुः मिथुनं, तत्र असुनः अपवादः असिः स्वरार्थः। यस्य धातोर्यत्कार्यम् असुन् प्रत्ययोक्तं तदत्रापि भवति इत्यर्थः इत्युक्तम्। अशेरदेवने युट् इत्यादि। अतः सुयशाः इत्यादीनि रूपाणि तत्र साधितानि। सुयशाः, सुयशसौ, सुयशसः इत्यादीनि। ततः नै हन एह च इति अग्रिमं सूत्रं पठितं। नै उपपदे सति हनधातोः असि प्रत्ययः भवति, धातोः एह इति आदेशश्च भवति। अनेह, अनेहसौ, अनेहसः इत्यादीनि रूपाणि तत्र साधितानि। ततः विधान्यो वेध च इति अग्रिमं सूत्रं पठितं। विपूर्वकात् धातोः असि प्रत्ययः भवति, धातोः स्थाने वेद इति च आदेशः भवति। ततः विदधातीति वेधाः इति रूपं साधितं। वेदः, वेधसौ, वेधसः इत्यादीनि रूपाणि साधितानि। इत्यादीनि च सूत्राणि गतपाठे पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। मिथुने सिः, मिथुनशब्दार्थमाः, उपसर्गविशिष्टो धातुर्मिथुनमिति, तथा च सोपसर्गात्
अशु धातोः असि प्रत्यय इत्यर्थः। असु धातुः इत्युक्तवान्, अशु इति कर्तव्यं। पूर्ववदिति अशेर्देवने स्तुतौ युडित्यर्थः। सुयशा इति असुनोपवादो सिः। नैहन एह च नञ्युपपदे हन हिंसागत्योरित्यस्मात् असि प्रत्ययो धातोरेहादेशश्चेत्यर्थः। विधायो वेध च विपूर्वाद्बुधाय धारणपोषणयोः इत्यस्मात् असिः स्यात् वेधादेशश्चेत्यर्थः। अयमादेशः सोपसर्गधातोः वेधा इति विष्णु च वेधा स्त्रीत्वाशीः इत्यमरः इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे उणादिप्रकरणस्य चतुर्थपादस्य दशमः पाठः प्रवृत्तः अभूत्। अधुना तावत् उणादिप्रकरणस्य चतुर्थस्य अस्य पादस्य अन्तिमः एकादशः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। तच्च भवति एवं नवोद्धुट् च इति क्षन्तव्यः, नुवोद्धुट् च इति। तत्र नुवः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। धुट् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति इति पदच्छेदः। तर्हि प्रकृते मिथुने सिः पूर्वच्च सर्वम् इत्यतः असिः इति अनुवर्तते। सम्यक् व्याख्याता सूत्रार्थं कथयति। नुवः, नुवः अर्थात् कोऽर्थः? अणुस्तुतौ इति धातोः इति भावः कथयति। अणुस्तुतौ अस्मात् असिः स्यात् तस्य धुडागमश्च। सम्यक् नोधाः ऋषिः इत्युच्यते। एवं खलु? तर्हि नु अस् धुडागमः प्रत्ययस्य, नु धस् गुणः धातुः, नो धस्, नो धस् नोधाः नोधसौ नोधसः, एवं रूपाणि अत्र भवन्ति। अग्रिमं सूत्रं भवति गतिकारकोपपदयोः पूर्वपदप्रकृतिस्वरत्वं च इति इत्यस्ति। तत्र गतिकारकोपपदयोः इति षष्ठी विभक्तेः द्विवचनान्तं भवति। पूर्वपदप्रकृतिस्वरत्वम् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। गतिश्च कारकञ्च गतिकारके तयोः गतिकारके उपपदे ययोः तौ गतिकारकोपपदौ शब्दविशेषौ तयोः गतिकारकोपपदयोः। सम्यक् पूर्वञ्च एतत् पदञ्च नाम पूर्वपदप्रकृतिस्वरत्वम् एतस्य विग्रहः द्रष्टव्यः। पूर्वञ्च एतत् पदञ्च पूर्वपदं प्रकृतेः स्वरः प्रकृतिस्वरः, पूर्वपदस्य प्रकृतिस्वरः पूर्वपदप्रकृतिस्वरः, एवं खलु? तस्य प्रकृतिस्वरस्य भावः पूर्वपदप्रकृतिस्वरत्वं प्रथमान्तम् इदं पदं भवति। च इति अव्ययं भवति। मिथुने सि पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। सूत्रार्थः द्रष्टव्यः। कथयति गतौ कारके च उपपदे नाम कश्चन धातुः, सः धातुः तत्र गति पूर्वपद तस्मात् नाम उपपदत्वेन गतिसंज्ञकः कश्चन शब्दः प्रयुक्तः स्यात् अथवा कारकं किमपि प्रयुक्तं स्यात्। धातोः असिः स्यात्, असि इति प्रत्ययः भवति। सम्यक्। अपि च किमुक्तं? गति अपि च कारके उपपदे सति प्रकृतिस्वरः जायते इति। एवं खलु? सः स्वरविशेषः अग्रे पठिष्यते अस्माभिः स्वरप्रकरणे। सम्यक्। अग्रे
पठामः, व्याख्यातारं पश्यामः, उदाहरणमादौ पश्यामः। मूले उक्तं किम्? असिः स्यात् नाम धातोः असिः इति भवति। अग्रे सुतपा इति रूपं साध्यमानं वर्तते। तर्हि सु उपपदत्वात् गतिसंज्ञा भवति, तस्य तपधातोः असि इति प्रत्ययः भवति। तदेव व्याख्याता कथयति, सा उपपदे तपसन्तापे इत्यस्मात् असिः, अतः सुतपस् विभक्तिकार्ये कृते सुतपाः, सुतपसौ, सुतपसाः इत्यादीनि रूपाणि भवन्ति। सम्यक्। अग्रे जातवेदाः, एवं खलु, जातं वेत्ति, जानाति, विदज्ञाने। तर्हि जात् इति कर्मणि उपपदे सति अम् आगच्छति, तस्य सुपोतः तु प्रातिपदिकवचने लोपः भवति। जात विद् अस् गुणः, जात वे दस्, जातवेदाः, जातवेदसौ, जातवेदसः इत्यादीनि रूपाणि सिद्धानि भवन्ति। सम्यक्। तत्र व्याख्याता अपि कथयन्नस्ति, जातशब्दे कर्मकारके उपपदे विदज्ञाने इत्यस्मात् असिः, असि प्रत्ययः भवति। तत् साधितमेव। अग्रे कथयति, पूर्वपदप्रकृतिस्वरविधानस्य कृत्यमाः, नाम किमर्थं पूर्वपदप्रकृतिस्वरः अत्र उच्यमानः वर्तते। तत्र कथयति, गतिकारकोपपदात् कृत् इति उत्तरपदप्रकृतिस्वरत्वे सति शेषस्य अनुदात्तत्वे प्राप्ते तस्य अपवादार्थमिदं। तत्र व्याख्याता नाम स्पष्टा एव अस्ति पङ्क्तिः, नाम तत्र किमुक्तं, नाम एकं सूत्रमस्ति, गतिकारकोपपदात् कृत् इत्यनेन उत्तरपदप्रकृतिस्वरत्वं प्राप्तं भवति। यदि तत् अत्र स्यात् तर्हि अवशिष्टस्य अनुदात्तत्वे प्राप्ते, अनुदात्तं प्राप्तं स्यात्, केन? अनुदात्तं पदमेकवर्जं तन्न भवतु, तदर्थं पूर्वपदप्रकृतिस्वरः अत्र उच्यते इति अत्र विशेषः भवति। नाम स्वरगतः अत्र विशेषः भवति। पूर्वपदप्रकृतिस्वरविषयश्च विस्तरेण अस्माभिः इतोपि तद्विषये स्वरप्रकरणे पठनीयम् अस्ति अग्रे। सम्यक्। ततः अग्रे सूत्रम् अस्ति, चन्द्रे मोडित् इति। चन्द्रे इति सप्तम्यन्तं भवति, मः इति पञ्चम्यन्तं भवति, डित् इति प्रथमान्तं भवति। सम्यक्। तत्र मिथुने सिः पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। सम्यक्। सूत्रार्थः उच्यमानः अस्ति व्याख्यात्रा, चन्द्रशब्दे उपपदे मां माने इत्यस्मात् असिः स्यात्, मा इति धातोः असि इति प्रत्ययः स्यात्, स च डित् इत्यर्थः, सः डित् इति भवति। सम्यक्। डित्वफलं तु चन्द्रमसौ इत्यादौ टिलोपः। सम्यक्। तर्हि रूपं किम् अस्ति? चन्द्रमाः इति साधने। मूलेपि सूत्रार्थं पश्यन्तः सन्ति खलु, चन्द्रोपपदात् माङः असिः स्यात् स च डित्। सम्यक्। तर्हि चन्द्र मा अस्, एवं खलु। टिलोपः एवं, माङः असिः स्यात् स च डित्, चन्द्र मा अस् इति खलु। ततः टेर्लोपः भवति, आकारः गच्छति, चन्द्रम अस्, चन्द्रमस् इति शब्दः जायते, तस्य पुल्लिङ्गे चन्द्रमाः, स्वादिषु कार्येषु कृतेषु चन्द्रमाः इति सिद्ध्यति। तर्हि तत्तु टिलोपः न भवति चेदपि चन्द्रमा इति लभ्यते एव खलु। अतः तत्र उक्तं डित्वफलं तु
चन्द्रमसौ इत्यादौ टिलोपः। तत्र चन्द्रमा चन्द्रमा अस् चन्द्रमस् औ इति भवति खलु। तर्हि किं कथयति? टिलोपः। नाम यदि द्विवचने टिलोपः न स्यात्, वस्तुतः एकवचने अपि टिलोपः एव अस्ति, परन्तु द्विवचने यदि टिलोपः न स्यात् तर्हि कथं रूपं स्यात्? चन्द्रमा अस्, सवर्णदीर्घं कुर्वन्तु, चन्द्रमास् औ, चन्द्रमासौ इति रूपं स्यात्। अपेक्षितं किमस्ति? चन्द्रमसौ इति अपेक्षितमस्ति। तच्च चन्द्रमस इति शब्दे सिद्धे एव सेत्स्यति। चन्द्रमसि इति च शब्दः कदा सेत्स्यति? यदा टेः लोपः भविष्यति। अतः डित्करणम् आवश्यकम्। अस्तु, अग्रे सूत्रं भवति वयसि धान्यः इति। वयसि इति सप्तम्यन्तं, धान्यः इति पञ्चम्यन्तं भवति। सम्यक्। मिथुने सिः पूर्ववच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। चन्द्रे मोडित् इत्यतः डितिति च अनुवर्तते। व्याख्याता सूत्रार्थं कथयति वयस् शब्दे उपपदे डुधाय धारणपोषणयोः इत्यस्मात् असि प्रत्ययः इति। तर्हि तत्र वयोधाः तरुणः इति रूपं साध्यते। तर्हि वयस् धा अपि च अस्, सः डित् टिलोपः, वयध् अस् वयधस् इति रूपं भवति। चन्द्रमस् इत्येतस्य यथा रूपाणि तद्वदत्रापि वयोधाः वयोधसौ वयोधसः। अत्रापि डित्करणस्य प्रयोजनं द्विवचनादौ भवति। सम्यक्। अग्रे सूत्रं भवति। व्याख्याता किं कथयति? ऋत्वोत्वादि, नाम वयसशब्दस्य ऋत्वं भवति हसि च इत्यनेन उत्वं च भवति, गुणः भवति, वयोधा इति भवति इति भावः। अस्तु, अग्रे सूत्रं भवति पयसि च। पयसि इति सप्तम्यन्तं, च इति च अव्ययपदं भवति। सम्यक्। तत्र वयसि धायः इत्यतः धायः इत्यनुवर्तते। मिथुने सिः पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। चन्द्रे मोडित् इत्यतः डित् इति च अनुवर्तते। अतः व्याख्याता तत्र सूत्रार्थं कथयति पयस् शब्दे उपपदे धायः असि प्रत्ययः स च डिदित्यर्थः। एवं खलु। अतः पयोधाः, तर्हि पयस् धा अस्, अस् अर्थात् असि टिलोपः, पयोधस् इति शब्दः सिद्धः भवति। पयोधाः पयोधसौ पयोधसः। मूले कथयति पयोधाः समुद्रो मेघश्च इति। पयः दधाति इति पयोधः। सम्यक्। व्याख्याता कथयति किमपि न स्पष्टमेव अस्ति। अग्रे साक्षात् अग्रिमसूत्रस्य आरम्भः क्रियते पुरसि च इति। पुरसि इति सप्तम्यन्तं, च इति अव्ययपदं भवति। तत्र वयसि धायः इत्यतः धायः इत्यनुवर्तते। मिथुने सिः पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। चन्द्रे मोडित् इत्यतः डितिति च अनुवर्तते। अतः सूत्रार्थः तत्र उच्यते पुरश्शब्दे उपपदे अपि धायः असि प्रत्ययः सः च डितित्यर्थः। सम्यक्। तर्हि पुरुस् धा उत्वं ऋत्वम् उत्वं गुणः पुरोधा अस्, एवं खलु। टिलोपादिकं कृत्वा पुरोधस् इति सिद्ध्यति। पुरोधाः पुरोधसौ पुरोधसः इति रूपं भवति। व्याख्याता कथयति पुरोधास्तु पुरोहितः इत्यमरः। सम्यक्। ततः अग्रे सूत्रं भवति पुरूरवाः। प्रथमविभक्तेः एकवचनान्तमेव इदं भवति। व्याख्याता कथयति इत्थं निपात्यते इत्यर्थः। निपातनमेवाह। नाम कश्चन पूर्वं ऋषिः, क्षन्तव्य राजा आसीत्, तस्य नाम इदं पुरूरवाः। निपातनप्रकारमेवाह। किम् आह मूले? नाम किं किमत्र निपात्यते? पुरुषस्य दीर्घः खलु।
इतेः असिश्च निपात्यते इति व्याख्याता कथयति। पुरून् रौति इति विग्रहः। क्षन्तव्यं, मूले किमुक्तं? पुरुषशब्दस्य दीर्घः। अस्तु, पश्यामः। तर्हि पुरून् रौति इति दीर्घः ऋशब्दे अस्मात् असिः नाम समग्रं प्रक्रियां दर्शयति। तर्हि रु अस् गुणावादेशौ रो अस् रव अस् रवस् पूर्वपदस्य दीर्घश्च इति। पुरु इत्यत्र यः उकारः तस्य दीर्घान्तादेशः। पुरु इति ह्रस्वोकारान्तस्तत्र शब्दः वर्तते। पुरून् रौति इति विग्रहः खलु कृतः। अतः पुरू किमायातं? ऋशब्दे अस्मात् असि गुणावादेशौ कृतौ खलु। तर्हि रवस् इति सिद्धं खलु। तर्हि पुरू रवस् पूर्वपदस्य दीर्घश्च इत्यर्थः। अस्तु, अलोन्त्यस्य इति भावः। नाम पूर्वपदे अपि यः उकारः वर्तते तस्य अन्ते विद्यमानस्य दीर्घः भवति इति भावः। एवं खलु। ततः अग्रे कथयति, पुरुरवस् इति सिद्धं खलु। तर्हि पुरुरवाः इति भवति। अग्रे कथयति, पुरूरवा बुधसुतो राजर्षिश्च पुरूरवाः इत्यमरः। बुधसुतः अपि भवति, राजर्षिः कश्चन अपि एतेन नाम्ना व्यवह्रियते, ज्ञायते वा। परन्तु मूले उक्तं खलु पुरुषशब्दस्य दीर्घः इति। अतः पुरुष इत्येतस्य इति न स्यात्, पुरु इत्येतस्य स्यात् इति भाति। अतः तत्र ष इति एकः अतिरिक्तः जातः अस्ति, सः कर्तनीयः तथा। यतः मया पाठभेदः अपि अत्र दृष्टः, तत्र पुरुशब्दस्य इत्येव अन्यत्रापि दृश्यते। व्याख्यायाः अभिप्रायः अपि स एव अस्ति। अस्तु, अग्रे सूत्रं पठामः। चक्षेर्बहुलं शिच्च इति। तत्र चक्षेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति, बहुलम् इति प्रथमान्तं भवति, शित् इति प्रथमान्तं भवति, च इति च अव्ययं भवति। मिथुने असिः पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। अतः सूत्रार्थः उच्यते व्याख्यात्रा चक्षिं व्यक्तायां वाचि अस्मात् असिः स्यात् स च बहुलं शिदित्यर्थः। सम्यक्। नृचक्षाः इति रूपं साध्यते। एवं खलु। षित् करणात् तिङ्क्षित् सार्वधातुः इत्यनेन सार्वधातुकसंज्ञा भवति खलु। ततः आर्धधातुकसंज्ञा अत्र न भवति। तस्मात् कारणात् वर्तते ख्यायादेशः न भवति इति प्रायः व्याख्यात्रा वक्ष्यते। पश्यामः, कथयति नृचक्षा इति। तर्हि किमासीत् सूत्रं? चक्षेर्बहुलं शिच्च। कथयति नृ शब्दे उपपदे चक्षिं धातोः असि। यद्यपि नृशब्दे उपपदे इति नोक्तं सूत्रे, तथापि बहुलग्रहणादेव इदमपि लभ्यम्। अग्रे विशिष्टः अर्थः अपि अत्र ज्ञेयः। नृशब्दे उपपदे चक्षुं धातोः असि का स्थितिः जाता? नृ चक्ष अस्। तस्य शित्वेन एतेनैव सूत्रेण तस्य शित्वमपि कृतं। सार्वधातुकत्वात् चक्षिणः ख्यायते, ख्यायादेशः न भवति इत्युच्यते। सम्यक्। तत् चक्ष इति तथैव तिष्ठति। अतः नृचक्षाः कश्चन राक्षसः आसीत्। नृचक्षाः, नृचक्षसौ, नृचक्षसः अथवा राक्षसस्य कृते उच्यमानं नामान्तरमिदं भवति इति भावः। अस्तु, अग्रे सूत्रं भवति उषः कित् इति। उषः इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं भवति। मिथुने असिः पूर्वच्च सर्वम् इत्यतः असिः इत्यनुवर्तते। सम्यक्। तत्र सूत्रार्थः भवति, व्याख्याता कथयति उषदाहे अस्मात् असिः स्यात् सः च कित्। एवं खलु। तर्हि उष अस् कित् भवति। उष इति
कित्वान्न लघुपदगुणः इति कथयति। उषः, उषसि, उषांसि इत्येवं रूपाणि ज्ञातव्यानि। अथवा पुल्लिङ्गे स्याद् वा तत्तु द्रष्टव्यं, पश्यामः। किं वदति अग्रे व्याख्याता प्रत्यूषो हर्मुखम् अहर्मुखं कल्यमुषः प्रत्यूषसि अपि इत्यमरः। तर्हि नपुंसकलिङ्गे अपि दृश्यते कोशपङ्क्तौ इति भाति। तथा चेत् उषः उषसि उषः उषसि उषांसि इत्यपि रूपाणि स्युः इति भावः। पुल्लिङ्गे चेत् उषाः उषसौ उषसः इत्येवम् अपि स्युः यदि पुल्लिङ्गे। सम्यक्। अग्रिमं सूत्रं पश्यामः। दमेरुनसिः इत्यस्ति। तत्र दमेः इति पञ्चम्यन्तं भवति, उनसिः इति प्रथमान्तं भवति। एवं खलु। व्याख्यात्रा सूत्रार्थः उच्यते दम उपशमे अस्मात् उनसिः प्रत्ययः इत्यर्थः। सम्यक्। अतः तत्र उदाहरणं साधनीयं। सप्तार्चिर्दमुनाः इति। तर्हि दमधातोः उनस्, उनसः उनस् इति अवशिष्यते। दम उनस्, दमुनस्, दमुनाः दमनसौ, दमुनसौ दमुनसः इत्यादीनि रूपाणि भवन्ति। सप्तार्चिः अर्थात् अग्निः, अग्नेः नामान्तरमिदं भवति। व्याख्याता कथयति सप्तार्चिर्दमुनाः शुक्रः। शुक्रस्यापि नामान्तरं भवति। प्रायः शुक्रस्य एव वा इति भाति। पश्यामः। इत्यमरः इति अमरकोशे इत्थम् उक्तं वर्तते इति भावः। अग्रिमं सूत्रं पठामः। अङ्गतेरसिरिरुडागमश्च। अङ्गतेरसिरिरुडागमश्च। तत्र अङ्गतेः इति पञ्चम्यन्तं भवति, असिः इति प्रथमान्तं भवति, इरुडागमः इति च इत्यपि प्रथमान्तं भवति। इरुड्चासौ आगमश्च इरुडागमः। व्याख्याता कथयति अगिधातोः असि प्रत्ययः इरुडागमश्च इत्यर्थः। तर्हि अगि इति त्वार्णं भवति, अङ्ग असि अङ्ग अस्, एवं खलु। इरुडागमः प्रत्ययस्य अङ्ग इर्, इरुटः इर् अवशिष्यते, अङ्ग इर् अस् अङ्गिरस् इति सिद्ध्यति। अङ्गिराः अङ्गिरसौ अङ्गिरसः ऋषिभेदः भवति। एवं खलु। यदि एकः एव सः ऋषिः कश्चन अभूत् ऐतिह्ये तर्हि तु अङ्गिराः इत्येव प्रयोक्तव्यम्। यदि अन्यस्यापि कस्यचित् नामान्तरं भवति तर्हि द्वित्वबहुत्वादिकमपि भवितुम् अर्हति प्रसङ्गानुरोधेन। अस्तु। अग्रे सूत्रं भवति सर्तेरपूर्वादसिः इति। सर्तेः इति तत्र पञ्चम्यन्तं भवति। ततः अपूर्वात् इति पञ्चम्यन्तं भवति। अपपूर्वः यस्मात् तत् अपूर्वं तस्मात् अपूर्वात् असिः, असिः इति प्रथमान्तं भवति। व्याख्याता कथयति सृगतौ अस्मात् अपपूर्वात् असि प्रत्ययः स्यात्। तर्हि अप् सृ अस्, असेः अस् अवशिष्यते। असि प्रत्यये धातोर्गुणः अप् सर् अस् अप्सरस् इति रूपं सिद्धं भवति। इति अस्ति। तर्हि मूले कथयति अप्सरसः, ततः पूर्वं कथयति अप्सरसाः, अप्सराः प्रायेण अयं भूम्नि। भूम्नि अर्थे अप्सराः इति प्रयुज्यते। अप्सराः अप्सरसौ अप्सरसः, एवं खलु। अप्सरसः इति बहुवचनान्तस्य बहुवचनान्तमपि रूपम् अत्र उक्तवान् अस्ति मूले। भूम्नि अर्थात् आधिक्ये इत्यपि वक्तुं शक्यते। अतः भूमन् शब्दः आधिक्यार्थे प्रयुज्यते। भूमा भूमानो भूमानः। अपि च स्वर्गवेश्यार्थे अपि अप्सरस् इति शब्दः प्रयुज्यते। अस्तु। तत्त्वबोधिनिकारः किं कथयति पश्यामः।
प्रायेणिति स्त्रियां बहुष्वप्सरसः स्यात् एकत्वे अप्सरा अपि इति शब्दार्णवः। अप्सरस्त्वप्सराः प्रोक्ताः सुमनाः सुमनस्तु इति द्विरूपकोशः। एकाप्सरः प्रार्थितयोर्विवादः इति रघुः उदाहरित्यापि दर्शयति। अस्तु, अग्रिमं सूत्रमधुना पठामः। सूत्रं भवति विधिभुजिभ्यां विश्वे इति। व्याख्यायामपि दृश्यते। तर्हि तत्र विधिभुजिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। विश्वे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृते सर्तेरपूर्वादसिः इत्यतः असिः इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति विदज्ञाने पालनाभ्यवहारयोः इत्यपि दृश्यते पाठभेदः। नाम धातोः अर्थनिर्देशपाठभेदः। अस्तु, आभ्यां विश्वशब्दे उपपदे असिः स्यात्, एवं खलु। तर्हि विश्ववेदाः इति साधने, एवं खलु। अग्रे व्याख्याता किं कथयति पश्यामः। सूत्रे विश्वे इति शब्दस्वरूपपरत्वेन सर्वार्थवाचकत्वाभावात् न स्मिन्नादेशः, एवं खलु। स्मिन् इति आदेशः न भवति इति। क्व चतुर्थ्यादिषु नैव सप्तम्यादिषु इति। विश्ववेदस्य विश्वे एवम् विश्वस्मिन् इति नास्ति इति भावः। नाम सर्वनामत्वमस्य नास्ति इति भावः। तदेव इति पङ्क्तेः अभिप्रायः। पुनः पठामः व्याख्यातुः पङ्क्तिः। सूत्रे विश्वे इति शब्दस्वरूपपरत्वेन शब्दस्वरूपमत्र गृहीतं वर्तते। सर्वार्थवाचकत्वाभावात्, नाम सर्वार्थवाचकत्वमत्र नास्ति, तर्हि सर्वनामत्वमपि न भवति। स्मिन्नादेशः न स्मिन्नादेशः, नाम स्मिन्नादेशः न भवति इति भावः। अस्तु, विश्वं वेत्ति इति विश्ववेदाः। तर्हि विश्व इति उपपदे विद् धातोः असि प्रत्ययः। विश्वविद् अस् धातोः गुणः। विश्ववेदस्, विश्ववेदाः, विश्ववेदसौ, विश्ववेदसः इति इमानि रूपाणि भवन्ति। सम्यक्। भुजधातोः विश्वभोजाः, राजा अथवा ईश्वरः। तत्र विश्व उपपदे तदेव विश्वं भुनक्ति अर्थात् पालयति इत्यर्थे। विश्व इति उपपदे भुजधातोः असि विश्वभोजाः। विश्वभोजस् इति नाम लघुपदगुणः अपि भवति। विश्वभोजस् इति शब्दः जायते। विश्वभोजाः, विश्वभोजसौ, भोजसः इत्यादीनि अत्र रूपाणि भवन्ति। सम्यक्। इति अयम् अत्र सूत्रे विशेषः भवति। अन्तिमं सूत्रमस्य पादस्य अस्य च पाठस्य वयं पठामः। वशेः कनसिः इति। तत्र वशेः इति पञ्चम्यन्तं भवति, कनसिः इति प्रथमान्तं भवति। कनस् इति प्रत्ययः भवति एषः, अस्य अनस् इति अवशिष्यते। व्याख्याता कथयति वशकान्तौ अस्मात् कनसि प्रत्ययः इत्यर्थः। तर्हि वश् अस् वश् अनस्। अग्रे कथयति कित्वादिति भावः, नाम सम्प्रसारणं। मूले कथयति खलु सम्प्रसारणं। व्याख्यातः तत्र उक्तं खलु सम्प्रसारणमिति कित्वादिति भावः। तर्हि वश् अनस् इत्यवस्थायां सम्प्रसारणं भवति। केन? ग्रहीजा वै व्यधि वष्टि। वष्टि अर्थात् तत्र वशधातोः ष्टिपानिर्देशः कृतः वर्तते। अतः सम्प्रसारणात् इति पूर्वरूपम् उष् अनस्, उशनस्। उशनाः तत्र मूले विसर्गः लुप्तः वर्तते, विसर्गः स्थापनीयः।
उशनाः, उशनसौ, उशनसः इत्यादीनि रूपाणि अत्र विभक्तिकार्ये कृते लभ्यन्ते. शुक्रः, शुक्राचार्यः अथवा ग्रहविशेषोऽपि भवति. तदेव कथयति व्याख्याता. उशना भार्गवः कविः, कविः इत्यपि भवति इत्यमरः इति अमरकोशे उक्तं वर्तते इति भावः. ऋदुशनस्पुरोदंसोनेहसाञ्च इत्यत्र सूत्रे उशनस् इति शब्दः पठितः खलु. सः एवं व्युत्पन्नः भवति, व्युत्पाद्यते. सम्यक्. अग्रे कथयति इत्युणादिषु चतुर्थः पादः. मूलेऽपि कथयति इत्युणादिषु चतुर्थः पादः. एवञ्च तत्र उणादिप्रकरणस्यास्य चतुर्थस्य पादस्य अन्तिमः 11 पाठः अस्माकं क्रमे सम्पन्नतां गतः. सम्पन्नतां च गतमिदं गतः अयं चतुर्थः पादः. अग्रिमपादस्य आरम्भं कृत्वा कुर्वन्तः वयम् अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः. नमः सर्वेभ्यः श्रोतृभ्यः.